ओम श्रीमद्भागवत गीताय ओम तत्सत् प्रथमो अध्याय अर्जुन विषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवश्चैव किं कुर्वत संजय संजय उवाच दृष्ट्वा तु पाण्डवानि कण्बूरं दुर्योधनस्तदा आचार्यम् उपसंगम्य राजा वचनम् अब्रवीत् पश्यैतां पाण्डुपुत्राणामाचार्यमहतीं चुमुं भूरां द्रुपदपुत्रेण तव शिष्येन धीमता अत्र शूरमहेश्वासा भीमार्जुनस्समायुधि जुजुधान विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्च कीतानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तीभोजश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमोजश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्वैव महारथाः अस्माकं तु विशिष्टा ये तानि बोधदिजुत्तम नायका मम सैन्यस्य संगार्थं तान् ब्रवीमि भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामाविकर्णश्च सौमदत्तिर्जयद्रथः अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहाराः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदम् एतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथाभागम् अवस्थिताः भीष्मम् एव भिरक्षन्तु भवन्तु सर्व एव हि तस्य संजनयन् हर्षं कुरु वृद्ध पितामहः सिंहनादं विनोदश्चै शङ्खं दध्नो प्रतापवान् ततः शङ्खश्च भर्जश्च पर्वाणकगोमुखाः शवशैवाभ्ययनन्त सह शब्दस्तु मूलो अभवत् ततः तैरहर्युक्तै महती सन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यशङ्खौदपधत्तनु पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पुण्ड्रं दन्धनौ महाशङ्खं भीमकर्माभिकोदरः अनन्तविजयं राजा कुन्तीपुत्रः युधिष्ठिरः नकुलः सहदेवस्य सुघोषमणिपुष्पकौ काश्यस्य परमेशस्य शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकीश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दध्नु पृथक् पृथक् सघोषधार्तराष्ट्राणां हृदयानि विदारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः पवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेश तदा वाक्यम् इदम् आह महीपते अर्जुन उवाच सैन्योरुभयोर्मध्ये रथं स्थापयामि अच्युत यावदेता निरीक्षे अहं योद्धृकामान् अवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्समामन् अवेक्षे अहं एते अत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धयुद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च प्रवीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरुनिति तत्र पश्यत् स्थितान् पार्थ पितॄन् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पौत्रान् पौत्रान् सखींस्तथा ससुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषीदन्निदम् अब्रवीत् अर्जुन उवाच दृष्ट्वान् सजनान् कृष्ण युयुत्सन् समवस्थितान् सिदन्ति मम गात्राणि मुखं च परिशुष्यति वैपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात् तक् चैव परिदच्यते न च शक्नुम अवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेय अनुपश्यामि हत्वा स्वजनम् आहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नु राज्येन गोविन्द किं
भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगा सुखानि च त इमे अवस्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पुत्राः श्यालाः सम्बन्धिनस्तदा एतान्न हन्तुमिच्छामि घ्नोतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतु किं नु मोहे कृते निहत्य धार्तराष्ट्रान्न का कृतिः स्यात् जनार्दन पापम् एवाश्रयेदस्मान् हत्यैतानाततायिनः तस्मान्नर्मः वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनान् हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येति न पश्यन्ति लोभ अपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयम् अस्माभिः पापादस्मान् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनाः धर्मे नष्टे कुलं कृतस्नम् अधर्मो अभिभवत्युत अधर्म अभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दृष्ट्वा सुवञ्चेयं जायते वर्णशङ्करः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णशङ्करकारकैः उच्यन्ते जातिधर्माः कुलधर्मस्य शाश्वतः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रम् अहोबत महत् पापं कर्तुं व्यवसिता वयं यद् राज्यसुखलोभेन हन्तुं स्वजनम् उद्धतः यदि माम प्रतीकारम् अशस्त्रं शस्त्रप्राणयः धार्तराष्ट्ररणे हन्तुम् अस्मे क्षमतरं भवेत् संजय उवाच एवम् उक्त्वा अर्जुनः शङ्खे रथोपस्थ उपाविशत् विसृज्य सशरं चापं शोकसंविघ्नः मानसः इति अर्जुन विषादयोग नाम प्रथमोऽध्यायः।